ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते कौमुदीयं विरच्यते। षड्कारकेषु कर्ताकारकं कर्मकारकं करणकारकं सम्प्रदानम् अपादानं तथा च सम्बन्धः अपि अस्माभिः दृष्टः। अवशिष्टं कारकमस्ति अधिकरणकारकम्। अद्य आरभ्य वयम् अधिकरणकारकविषये नाम सप्तमी विभक्तिविषये अध्ययनं कुर्मः। स्क्रीन शेयर करोमि। इदं दृश्यते खलु। अधिकरणं नाम किम् इति प्रथमः प्रश्नः भवति। तस्य कृते पाणिनिवर्यैः इदं सूत्रं रचितम्। आधारोऽधिकरणम्। आधारः अधिकरणं। यः आधारः भवति तस्यैव परं नाम वर्तते अधिकरणम् इति उच्यते। तस्य व्याख्या एवं क्रियते सूत्रस्य। कर्तृकर्मद्वारा तन्निष्ठक्रियायाः आधारः कारकम् अधिकरणम् अथवा अधिकरणसंज्ञः स्यात् इति। नाम यः आधारः, कः आधारः? यः क्रियायां निष्ठः आधारः भवति सः केन क्रियते उच्यते। कर्तृद्वारा सः तन्निष्ठ आधारः भवति अथवा कर्मद्वारा तन्निष्ठक्रियायाः आधारः भवति। सः आधार एव अत्र अधिकरणसंज्ञया ज्ञायते। That which is related to the action, that is called अधिकरणं। वेरी सिंपल व्याख्या। कर्तृकर्मद्वारा तत्र आधारः आवश्यकः भवति, क्रियायाः आधारः। उदाहरणेन स्पष्टताम् आयाति। उदाहरणमस्ति कटे आस्ते। रामः कटे आस्ते अथवा बालकः कटे आस्ते। हियर आस्ते means to sit down. He sits on mat. Rama or balaka sits on mat. So here there is a adhar, which kriya? Asana kriya, upaveshana kriya. तस्य क्रियायाः आधारः। किन्तु कुत्र वर्तते सः आधारः इति चेत् कटे आस्ते। कटे उपवेशनं कर्तृद्वारा क्रियते इति कृत्वा कर्तृद्वारा तन्निष्ठक्रियायाः यः आधारः तस्य अधिकरणसंज्ञा भवति। अधुना अधिकरणसंज्ञां प्रतिपादयितुं का विभक्ति उपयुज्यते इति चेत् अग्रिमं सूत्रं भविष्यति सप्तम्यधिकरणे। तेन यद्यद् अधिकरणसंज्ञकं भवति तस्य सप्तमी विभक्ति इति अर्थः। उदाहरणं कटे। कटः इति आधारः वर्तते आसन उपवेशन क्रियायाः अथवा आसन क्रियायाः इति कृत्वा तस्य सप्तमी विभक्ति कृता। कटे शेते अन्यद् उदाहरणं तादृशमेव उदाहरणमस्ति। सः कटे शेते। He sleeps on mat. So कटः is becoming आधार। कर्तृद्वारा शयनरूपी क्रियायाः आधारः अस्ति इति कृत्वा तस्य अधिकरणसंज्ञा। सप्तम्यधिकरणे इति सूत्रेण तत्र सप्तमी विभक्ति आनीता। कटे इति सप्तमी कृता। स्थाल्यां पचति इति अपि एकं प्रसिद्धम् उदाहरणं। तत्रापि अत्र तण्डुलान् पचति सः अथवा पाचकः स्थाल्यां तण्डुलान् पचति इति वाक्यमस्ति। अत्र कर्ता अस्ति सः अथवा पाचकः। कर्म किमस्ति? तण्डुलान्। अत्र तण्डुलान् तण्डुलकर्मद्वारा तन्निष्ठक्रिया क्या? पाचनक्रिया। पाचनक्रियायाः आधारः कः?
इति चेत् स्थाली। स्थाली आधारः वर्तते तण्डुलरूपिपाचनक्रियायाः इति कृत्वा तण्डुलकर्मद्वारा पचनरूपिक्रियायाः आधारः यद् तत् अधिकरणसंज्ञकं भविष्यति। अधिकरणसंज्ञकम् अस्ति इति कृत्वा तस्य सप्तमी विभक्ति कृता, स्थाल्याम् इति तस्य सप्तमी कृता। अधुना तदेव सूत्रं पुनः अहं प्रतिपादयामि। सप्तम्यधिकरणे च गतसूत्रे किं दृष्टं? सूत्रे अधिकरणं नाम किम् इति पठितम्। अधिकरणं नाम किम् अथवा आधारः कः इति सम्यक्तया अधीतम्। अधुना यद्यद् अधिकरणसंज्ञकं भवति तस्य का विभक्ति अथवा अधिकरणं कस्यां विभक्तौ भवेत् इति प्रश्नश्चेत् उच्यते सप्तम्यधिकरणे च। अधिकरणे सप्तमी विभक्ति भवेत् इति अर्थः। सरलं वर्तते, बहु सरलम्। अधिकरणे सप्तमी स्यात्, एवमेव अर्थः वर्तते। चकारः किमर्थं स्थापितः तत्र? उच्यते, एकं सूत्रम् अस्माभिः पठितमासीत्, दूरान्तिकार्थेभ्यः तद्योगे द्वितीया तृतीया इत्यादिकं सर्वं भवति। चकारयोजनेन तत्र सप्तमी अपि भवति इति तस्य अर्थः भविष्यति, पश्यामः अनन्तरम्। एषा पङ्क्ति अधिष्यते अस्माभिः अपि। किञ्चित् अधिकरणे सप्तमी इति विषयम् अग्रे नयामः, पुनः चकारं प्रति आगच्छामः। अधिकरणे सप्तमी स्यात्। अयम् अधिकरणे नाम आधारः। आधारः कतिविधः भवति इति प्रश्नः। आधारः यः उक्तः सः कतिविधः इति चेत् उच्यते औपश्लेषिकः, वैषयिकः, अभिव्यापकः च इति आधारस्त्रिधा। आधारः त्रिधा भवति, त्रिप्रकारको भवति। आधार is defined as three types: औपश्लेषिक, वैषयिक and abhivyapaka. Now we will see each example of each adhara. So let's understand the simple sutrartha. The 7 case affix is used when sense is that of location. Whenever we want to show location, we have to use 7th case, 7th vibhakti. Simple. Adharah adhikaranam. So whenever adhikaranam is shown, adhara is shown, to show that adhara or adhikaranam in sentence, we need to use 7th case. Okay. Then thereafter this line chakar grahanam kimartham, that's how they say, as well as after the word meaning distant and near, we have to use 7th case. That is durat अंतिकार्थेभ्यः सप्तमी विभक्ति भवति इति अर्थः। पुनः पश्यामः तस्य विषये। अधुना आधारविषये किञ्चित् अग्रे सरामः। औपश्लेषिकः आधारः। औपश्लेषिकः नाम किम्? उच्यते उपश्लेषः। उपश्लेषः नाम संयोगः, यत्र संयोगः भवति, वस्तुद्वयोः यत्र संयोगः भवति, एकदेशसंयोगः। वस्तुनः अथवा वस्तुद्वयस्य एकदेशसम्बन्धसंयोगः यत्र भवति सः आधारः औपश्लेषिक आधारः इति शब्देन प्रसिद्धः भवति। उदाहरणं प्रतिपाद्यते, कटे आस्ते। आस्ते means to sit down. Now, does he sits on whole mat or ekadesha? Only ekadesha. So whenever there is a sambandha between kata and that balaka, there is not abhivyapaka or vaishayik saptami, vaishayik adhara. That is aupashleshika adhara. Okay. औपश्लेषिकः आधारः सर्वतो व्याप्तः न भवति, एकदेशी व्याप्त भवति इति अर्थः। एकम् उदाहरणं तत्र प्रदत्तं, कटे आस्ते इति एकं, कटे शेते इति द्वितीयं, सम्पूर्णे कटे शेते इति न। कटस्य एकदेशी भाग व्याप्तः भवति बालकेन अथवा
यः शेते तेन। अस्तु, स्थाल्यां पचति तथैव इदमपि औपश्लेषिकम् उदाहरणम्। इदमपि स्थाल्यां पचति। स्थाल्यां किं पचति? तण्डुलान् पचति, शाकं पचति, यत्किमपि अस्ति तत् स्वीकर्तव्यम्। अत्र स्थाली इति शब्दस्य पॉट इति अर्थः स्वीकर्तुं शक्यते। स्थाली इत्यस्य स्थालिका इति अपि अर्थः भवति, किन्तु अत्र पारम्परिक उदाहरणम् अस्ति इति कृत्वा तस्य ट्रान्स्लेशन् पॉट इति कुर्वन्ति। स्थाल्यां पचति, in the pot he cooks. Okay, that was Aupashleshika. What is the speciality about Aupashleshik Saptami? So you have to remember there would be Adhara Padartha and Adheya Padartha. Adheya means that which is supported, and that which is supporting, that is called Adhara. So let's take Kata is supporting and Adheya is that whoever is sitting on that, Balakah. Or another example we can take as Sthali is Adhara and Tandulan are Adheya. So between Adhara and Adheya there would be Sanyoga, there would be Sambandha. But that Sambandha, that Sanyoga will not be Abhivyapaka. Sarva avayaveshu vyaptah na bhavati, एकदेशी संयोगः भवति। किसी थोड़ा सा संयोग उसका होता है, एक पार्ट का, पूरा नहीं। उदाहरण से आगे वाले जो एग्जांपल्स बताऊंगा उससे समझ में आ जाएगा। अगला आधार है वैषयिक आधार। जी, क्वेश्चन, स्थाल्यां पचति, राइट? It might take up the entire pot. You don't cook in one part of the pot. Whenever we put a cooker or any vessel, half part can be occupied with tandula or water, but half part remains as it is. When I will explain the example of abhivyapaka, then you will come to know what is the difference between aupashleshika and abhivyapaka, right? Then if thereafter Shanka remains, then I will explain again. Okay. This Shanka will continue in after Abhivyapaka Saptami. Now let's focus on Vaishayika Saptami. Vaishayika Saptami means about something, desire, we should have desire, etc. Vaishayik means, like example is very famous, Mokshe Ichha Asti. मोक्षे इच्छा अस्ति। अत्र विषयः कः अस्ति अस्माकं? मम मोक्षे इच्छा अस्ति। अत्र विषयः कः? इच्छा कस्मिन् विषये वर्तते? कस्यां विषये वर्तते? मुक्ति विषये अथवा मोक्ष विषये की इच्छा अस्ति इति कृत्वा तत्र विषयः अस्ति मोक्ष, मोक्ष विषयक इच्छा अस्ति इति कृत्वा तत्र वैषयिक सप्तमी। वैषयिक मतलब किसी विषय के बारे में इच्छा होना। मोक्षे इच्छा अस्ति इति एकम् उदाहरणम्। अन्यद् उदाहरणं वदामि। मम रुचिः अस्ति, मम रुचि व्याकरणे अस्ति। अधुना अत्र रुचि विषयः कः? रुच्याः विषयः कः? अथवा रुचेः विषयः कः इति वक्तव्यं। रुचेः विषयः कः? व्याकरणम् इति कृत्वा तत्र वैषयिक सप्तमी वर्तते। वैषयिक सप्तमी स्पष्टा खलु? अधुना अभिव्यापकं प्रति गच्छामः। अभिव्यापक शब्द एव प्रतिपादयति। अभि नाम सर्वतः, व्यापकं नाम pervaded, all pervaded, everywhere pervaded. For example, very famous example is सर्वस्मिन् आत्मा अस्ति। आत्मा अस्ति, कुत्र अस्ति आत्मा? सर्वस्मिन् अस्ति, सर्वेषु प्राणिषु, सर्वस्मिन् जगति अस्ति इति वक्तव्यम्। सर्वस्मिन् यदि वदामः चेत् कुत्र नास्ति इति प्रश्नः न सम्भवति। यदा सर्वस्मिन् वदामः तदा कुत्र कुत्र नास्ति इति प्रश्नः सम्भवितुं न शक्नोति। उदाहरणम्, अन्यद् उदाहरणं, लौकिकम् उदाहरणं प्रतिपादयामि। इदं तु वैदान्तिकम् उदाहरणं। तिलेषु तैलं भवति।
तिलेषु तैलं भवति. Oil is all pervaded in sesame seed. Now, तैलं कुत्र न भवति तस्मिन् पदार्थे एकम एक, if we take a sesame seed and if we try to find that, oh, I need to get oil, but in which part I am not going to get the oil of that sesame seed. There is no part. So every part is pervaded by oil only. Whatever part you take of that sesame seed, you will find oil. Means what? अभिव्यापक सप्तमी तत्र वर्तते. आधारः अभिव्यापक. तत्र आधेय तैल पदार्थः आधेय वर्तते. तस्य आधार किं? sesame seed is आधार. So that which is all pervaded is called अभिव्यापक. अभिव्यापक सप्तमी. तो आधेय जो वस्तु है वो अपने आधार में संपूर्ण अवयवों में व्याप्त है. आधेयम यत् तैलम वर्तते तत्तैलम आधार रूपी यत् तिलम वर्तते तस्य तिलस्य संपूर्णेषु भागेषु संपर्णेषु अवयवेषु व्याप्तं भवति इति कृत्वा तत् तिलेषु इति अभिव्यापक आधारः वर्तते. तिलाः अभिव्यापक आधारः वर्तते. इदं स्पष्टम्. अधुना अधुना वदन्तु औपश्लेषिक सप्तमी तथा अभिव्यापक सप्तमी अत्र कः भेदः? यदा वयं वदामः स्थाल्यां पचति, स्थाल्यां नाम पॉट मध्ये संपूर्ण पॉट मध्ये पच्यते वा? तत्र कश्चन भागः तथैव अवशिष्टः भवेत्. संपूर्ण भागः यदि तत्र तण्डुलाः एव स्थाप्यन्ते चेत् उष्णता कथं तत्र आयाति? सारा भरी दिया कुकर, उसमें हवाई जाने के लिए अवशिष्ट नहीं रहा भाग, तो कहाँ से पचेंगे? नहीं पकेंगे ना. इट शुड बी क्लियरर नाउ. अभिव्यापक. ओके. सो जस्ट लाइक आप कालिदास के बारे में बताते थे. कालिदास वृक्ष की एक डाली पर बैठ का आधार लेके बैठे थे. हाँ, तो औपश्लेषिक कम्स इन द सप्तमी. हाँ, औपश्लेषिक सप्तमी. तत्र शाखायाः तथा कालिदासस्य सम्बन्ध एकदेशी भवति. सम्पूर्णवृक्षे सः न उपविशति खलु. कालिदासः वृक्षे उपविशति, इवन दो वी से वृक्षे उपविशति, बट that is औपश्लेषिक. He doesn't he does not sit on whole vriksha, but one part of that. That is called औपश्लेषिक. Even though we do a prayoga, kate aste means to upavishati, but he does not sit on whole part. Only ekadeshi sambandha tatra vartate. But we use this kind of prayoga, kate aste, vrikshe aste, sthalyam pachati, etc. etc. It should be simple. One example can you give? Vaishek saptami, abhivyaapak saptami and औपश्लेषिक saptami. औपश्लेषिक आसन्दे उपविशति. आसन्दे उपविशति. गुड. वृक्षः भूमौ अस्ति. अच्छा, हाँ, वृक्षः भूमौ अस्ति. भूम्याम् इत्यपि स्त्रीलिंग शब्द खलु. भूमिः. आम्, भूम्याम् अस्ति इत्यपि वक्तुं शक्यं. भूम्याम् इति एकः शब्दः, भूमौ इति अपरः. द्वेधा रूपं भवति तस्य सप्तमी. So that will be औपश्लेषिक. औपश्लेषिक शब्द. Can we say सर्वस्मिन् वायुः अस्ति? वायुः सर्वस्मिन् भवति. आम्, पंचमहाभौतिकं यद्यद् भवति तत्र वायुः तु भवति एव. जलं भवति, वायुः भवति. यद्यत् दृश्यते, दृश्यमाना या वस्तु वर्तते तत् पंचमहाभूतात्मकं वर्तते. तत्र पंचमहाभूतानि अंशतः भवन्ति एव.
संस्कृत विषये इच्छा, संस्कृत अध्ययने इच्छा। हाँ, संस्कृत अध्ययने इच्छा अस्ति। अहं संस्कृतम् अधीतुम् इच्छामि इति वाक्यं सप्तमी यदि उपयोक्तुं प्रयतामहे चेत् संस्कृते अभिरुचिः अस्ति, संस्कृत अध्ययने प्रीतिः अस्ति इति वक्तुं शक्यते। अभिव्यापकस्य इतोपि एकम् उदाहरणं। So like when we say aham New Jersey Rashtre Vasami, so is this New Jersey Rashtra is considered as a Adhar? Adhara, yes. It is going to be Adhara, but Aupashleshika Adhara. You are going to stay in one part of New Jersey. Okay. परमात्मा सर्वस्मिन् अस्ति। हाँ, परमात्मा सर्वस्मिन् वर्तते, सर्वस्मिन् अस्ति। अथवा दुग्धे सर्पिष् भवति। सर्पिष् इत्युक्ते घृतं भवति। अस्तु, अग्रे सरामः। अधुना तत्र अयम् इदं वाक्यं प्रयुक्तमासीत्, चकारात् दूरान्तिकार्थेभ्यः। यदि दूरं शब्दः अथवा अन्तिकशब्दः उपयुज्यते तेन सह किं भवति? उच्यते चकारग्रहणेन तत्र सप्तमी अपि भवति। नाम सप्तमी अपि भवति इति वक्तुं पूर्वं तत्र अन्याः अपि विभक्तयः भवेयुः। तस्य कृते एकं सूत्रमासीत्, दूरान्तिकार्थेभ्यः इति एकं स्वतन्त्रं सूत्रं। तेन किं भवति? तेन विभक्तित्रयेन सह चतस्रः विभक्तयः फलिताः। दूरान्तिकार्थेभ्यः इति कथनेन तत्र द्वितीया विभक्ति भवति, तृतीया विभक्ति भवति, पंचमी विभक्ति भवति। सूत्रमेव तादृशं वर्तते। अत्र चकारः उपयुक्तः, चकारग्रहणेन पुनः सप्तमी अपि भवति इति विभक्ति अर्थ फलितः अत्र। नाम यदा यदा दूरं शब्दः, दूरे शब्द, दूरात् शब्द इति किमपि उपयुज्यते तत्र तत्र द्वितीया अपि कर्तुं शक्या, तृतीया अपि कर्तुं शक्या, चतुर्थी पंचमी अपि कर्तुं शक्या, सप्तमी अपि कर्तुं शक्या। अत्र उदाहरणं प्रदत्तं, वनस्य दूरे सप्तमी कृता, वनस्य अन्तिके सप्तमी विभक्ति प्रयुक्ता। तृतीया अपि कर्तुं शक्या, द्वितीया अपि कर्तुं शक्या, पंचमी अपि कर्तुं शक्या इति अर्थः चकारग्रहणेन। अधुना कानिचन वार्तिकानि तत्र सन्ति, वार्तिकानाम् अभ्यासः कुर्मः। वार्तिकमस्ति, क्त प्रत्ययः भवति खलु, तक्स्य इन् विषयस्य कर्मणि उपसंख्यानम्, टक्स्यन् विषयस्य कर्मण्युपसंख्यानम् इति वार्तिकम्। नाम क्त प्रत्ययस्य यदा यदा उपयोगः क्रियते तेन सह यदि इन् प्रत्ययः उपयुज्यते तदा यत् कर्मपदं भवति तस्य सप्तमी विभक्ति भवति इति अर्थः। अधुना उदाहरणम् एकवारं स्पष्टीकरोमि। अधीति व्याकरणे वस्तुतः अधीतम् इति क्तप्रत्ययान्तं रूपम्। अधीतं नाम पठितं। किं पठितं? व्याकरणं पठितं। तेन पुरुषेण, तेन विद्यार्थिना व्याकरणम् अधीतम् इति वाक्यम्। अधुना क्तप्रत्ययान्तरूपम् अस्ति अधीतं। तत्र यदि इन् प्रत्ययः उपयुज्यते, इन् नाम कथं? योगिन्, योगिन् इति शब्दः, जटिन्, मुण्डिन्, येन मुण्डनं कृतः सः मुण्डी, दण्डिन्, इन्नन्त प्रत्यय यस्य सविधे दण्डः वर्तते, दण्डी, योगी इत्यादिकं सर्वं वर्तते खलु। तथैव अधीतम् इत्यस्य कृते इन् प्रत्ययः यदि उपयुज्यते, येन अध्ययनं कृतम् अथवा यः अध्येता वर्तते, पठिता वर्तते, तस्य नाम अधीति इति भवति। इन् प्रत्ययं कृत्वा अधीति इति रूपं साध्यते। तस्य यत् कर्मपदम् आसीत्, कस्य? अधीतम् इत्यस्य। किम् अधीतं? व्याकरणं।
तत् कर्मणि सप्तमी विभक्ति कर्तव्या इति वार्तिकार्थः वर्तते। अधीति अधुना व्याकरणम् इति आसीत्, व्याकरणे इति भवति। किं किम् आवश्यकम् अत्र? अत्र तप्रत्ययान्तरूपं प्रथमं भवेत्, ततः तप्रत्ययान्तरूपात् इन् प्रत्यय यदि कृतः वर्तते तदा पूर्वं यद् वाक्यम् आसीत् तत्र यत् कर्मपदम् आसीत् तस्य सप्तमी विभक्ति कर्तव्या। अधीतं व्याकरणम् इति आसीत्, अधीति व्याकरणे इति कृतम्। अधीतम् अनेन इति विग्रहे इष्टादिभ्यः कर्तरि इणि प्रत्ययः कृतः। कस्मिन् अर्थे कर्तरि अस्ते अनेन सूत्रेण इणि प्रत्ययः कृतः, तदेव स्पष्टीकृतम्। So the word like adhitin, who has learnt or who has been learning, is called adhyeta, adhiti. Udharanam diyate grihiti, one who has comprehended, that is called grihiti. Examples. So okay, adhitam was a kta pratyayanta rupam, then in pratyay has been added, in pratyaya. So it becomes adhiti. Adhiti means what? One who has studied, one who is being, one who is studying is called adhyeta or adhiti. Meaning is same. What? So with ta pratyaya it would be adhita. Adhitam is Sri Napusakalingam. Tena vyakaranam adhitam. Vyakaranam is Napusakalinga shabda iti kritva adhitam iti kritam. If he has studied Gita, you would say Adhita Gita. Okay. If there is a Granta Shabda, then Adhitaha Grantaha. That how it used to be, when only Ta Pratyay was used. But when we add In Pratyay to that Ta Pratyayanta Rupam, it would become Adhiti. So Adhiti, it can be Pullinga Shabda, it can be Strilinga Shabda, doesn't matter. Adhiti, one who has studied, one who has words. So if you have adhitam is a napumsakalinga and adhitaha is a pullinga, adhita is strilinga. But when you add this in pratyaya, all of them become adhiti. Adhiti, why? Because this pullinga, strilinga and napusakalinga vichara, it depends upon karma. So now while adding in pratyay, it doesn't look upon pullinga, strilinga, napusakalinga. Rupam will be kta pratyayanta rupam. While adding in pratyaya, there is no categorization whether that is pullinga shabda or strilinga shabda. Directly we are going to find kta pratyayanta rupa, and with we will add in pratyayanta rupam along with that shabda. So main pratipadikam would be adhita. Even we are not going to add ma or visarga or a, because kta pratyayanta is adhita. Then we will add in pratyay, it would become adhiti. Adhitin it becomes, then when we decline, then it goes like yogi, yoginau, yoginah, adhiti, adhitinau, adhitinah. ऐसा वो चलेगा, है ना? Thank you so much. तथैव परिगणिति यज्ञिके, यज्ञ विषयक he has studied. Amnati Chandasi, he is well versed in Chandasi. Chandasi means Vedeshu अथवा Vede. Okay. Another Vartikam, one Vartikam we have finished. Now let's see another one. It's very simple. Sadhva sadhu prayogecha. Sadhva sadhu prayogecha means what? Whenever we are using the word sadhu or asadhu, then we have to use Saptami Vibhakti along with those words which are connected with sadhu shabda. For example, Krishna matari sadhuhu. Sadhuhu hitakari vartate iti artha. Krishna sadhuhu vartate. Kasya krite sadhu vartate? So sadhuhu means sajjana purusha.
हितकारी पुरुषः, सज्जनः पुरुषः, we can take even सज्जनः अर्थ, हितकारी. कृष्णः मातरि साधुः, he doesn't do something like he doesn't hurt mother or something like that. असाधुः मातुले, मातुलः कंसः खलु, कृष्णः मातुले असाधुः. स्पष्टम्, इतोपि स्पष्टता आगच्छति. The word sadhu and asadu governs the locative of the that towards whom goodness, here sadhu means goodness or badness is shown. So matari sadhuhu, asadhuhu matule, both way we can take. साधु का मीनिंग हम योग्य अयोग्य ऐसे भी कर सकते हैं, राइट. हम लोग कहते हैं कि ये साधु प्रयोग नहीं है, ये शब्द साधु शब्द विशेषण हो सकते हैं, यहाँ विशेषण के तौर पर ही उन्होंने यूज किया है. साधु का अर्थ होता है जो अच्छा होता है, तो गुड होता है, तो गुडनेस. तो हियर दे हैव टेकन एज गुडनेस और इल बिहेव. असाधु मीन्स इल बिहेव, but ill behave doesn't happen with matari, doesn't happen with mata. So they have changed example a little bit. Asadhu matule, asadhuhu matule, that's how they have taken. In this example they haven't, they just continued with matari sadhuhu asadhuhu va. Matari means towards matari, here sadhuhu krishno matari. So that mata शब्द get it सप्तमी विभक्ति, right? एक वचनम अस्ति. माता मातारो मातारः मातारम, क्षम्यतां, माता मातरौ मातरः मातरं मातरौ मातुः, मात्रा मातृभ्यः मातृभिः मात्रे मातृभ्यः मातृभ्यः मात्रे मातुः मातृभ्यः मातृभ्यः मातुः मातृभ्यः मातुः मातोः मातॄणां मातरि मात्रोः मातृषु मातरि इति एकवचनम्. हे मातः, हे मातरौ, हे मातरः, like this it goes. द्वितीय बहुवचनं मया उक्तं मातृः इति न. अस्तु, इदं स्पष्टं सर्वम्. एतत् अवगतं खलु. अधुना एकं पुनः एकं मुख्यं वार्तिकं वर्तते, तत् समापयामः. निमित्तात् कर्मयोगे. निमित्तं नाम फलं. यदि किमपि फलम् इष्यते, किमपि कार्यं कर्तुं, तस्य कृते यद् निमित्तं वर्तते तत्र सप्तमी विभक्ति प्रयुज्यते. उदाहरणं किम्? उदाहरणं प्रसिद्धम् उदाहरणम् अस्ति. चर्मणि द्विपिनं हन्ति दन्तयोर्हन्ति कुञ्जरं, केशेषु चमरिं हन्ति सिम्नि पुष्कलको हतः इति भाष्यवचनं वर्तते. चर्मणि द्विपिनं हन्ति. द्विपिनं नाम व्याघ्रं. व्याघ्रं हन्ति जनाः व्याघ्रं हन्ति. निमित्तं किम् अस्ति? व्याघ्रहननस्य निमित्तं किं वर्तते? किमर्थं व्याघ्रं हन्ति? चर्मणि. चर्मणः कृते चर्मणि इति सप्तमी विभक्ति. चर्मणि निमित्तं वर्तते. तन्निमित्तं तत्फलं भवति हननक्रियायाः इति कृत्वा तत्र निमित्तात् कर्मयोगे किं भवति? सप्तमी विभक्ति भवति. That is, Vartikartha is the locative is sometimes used to denote the object or purpose for which anything is done. For example, Charmani Dvipinam Hanti. First example is clear. Now let's move to next one. What is Dvipinam? Vyagram va simham va. Tasya charma, tasya skin very useful bhavati. Meditation ityasya krite. It's very useful to do meditation, right?
So it is needed. When there is a Vyaghra charma, other pranis doesn't bother. They don't come near to that yogi. That is the use of, because it smells like a Vyaghram, right? So Oh, I didn't know that. yeah, that's how they use. I thought that keeps you warm or something, and so that's why they were using, you know. That is also one purpose, but when like we to prevent wetness and all that. That's how they used to kill. बेचारा व्याघ्र भी कम हो गए उसी कारण. ठीक है. चर्मणि द्विपिनम हंति हो गया. दंतयोः हंति कुंजरम. कुंजरम नाम व्याघ्रम. किम? एलिफेंट. गजम हंति. जनाः गजम हंति. किमर्थम? दन्तयोः. अत्र निमित्तं किम् अस्ति? तस्य हननक्रियायाः निमित्तम् अस्ति दन्तः. दन्तस्य कृते अथवा दन्तयोः कृते. दन्तयोः इति द्विवचनं प्रयुक्तं यतोहि हस्तिनः द्वे दन्तद्वयं भवति इति कृत्वा दन्तयोः इति सप्तमी विभक्ति द्विवचनम् उपयुक्तं. चर्मणि इति एकवचनं, दन्तयोः सप्तमी द्विवचनम्. अस्तु. केशेषु चमरीं हन्ति. चमरीं नाम गां हन्ति, धेनुं हन्ति. किमर्थं? केशेषु. केशेषु चमरीं हन्ति. For chamari, cow is very useful. Cows here are useful, right? What is that? Chamari? चमरी कैसे, अभी क्या शब्द बताओ उसके लिए? जो राजा के ऊपर ऐसे ये करते, देखो. Oh yeah, like a fan. Like a fan. हाँ, that is called chamari. और सिम्नि पुष्कलको हतः. पुष्कलकः नाम सः मृगः भवति यस्य नाभौ किं भवति तत्? Is not chamari is not exactly fan, right? Chamram. Kind of the Chamaram. when